अश्वरोजमानस्य कञ्चलगोत्रोद्भवस्य पूर्णचन्द्रामनामधेयस्य लक्ष्मीप्रकाशमनामदेवत्यः स्वपुत्रकस्य भ्रान्द्रस्य क्षयमश्चर्य दैत्यविजयाभायोरोग्यप्रयाभिनामञ्चाष्टकाम्याद्धफलदत्यब्धं चन्दकुलगोत्रोद्भवस्य चिनहनुमन्तरामनामधेयस्य विजयलक्ष्मीनामदेवत्यः क्षयमश्चर्यविजयाभायोरोग्यप्रयाभिनामञ्चाष्टकाम्याद्धफलदत्यब्धं अश्वरोजमानस्य इक्ष्वाकुलगोत्रोद्भवस्य रविकुमारनामधेयस्य सुजातनामदेवत्यः दात्रलिखितनामदेवत्यः दात्रनन्वितानामदेवत्यः वेयिनोलगोत्रोद्भवस्य सत्यनारायणनामधेयस्य अजितानामदेवत्यः अश्वरोजमानस्य आरुवेलगोत्रोद्भवस्य काळेश्वररावनामधेयस्य लक्ष्मीनामदेवत्यः उल्लोटगोत्रस्य प्रसादनामधेयस्य नागमनामदेवत्यः सहकुटुम्बानां क्षेमश्चर्य दैत्यविजयाभायोग्यप्रयाभिनामञ्चाष्टकाम्याद्धफलदत्यब्धम् अश्वरोजमानस्य कोतगोलगोत्रोद्भवस्य कृष्णारेड्डिनामधेयस्य पद्मावतीनामदेवत्यः नरेन्द्ररेड्डिनामधेयस्य गान्धिरेड्डिनामधेयस्य वसिष्ठगोत्रोद्भवस्य रोजानामदेवत्यः श्रीनिखानामदेवत्यः जयवेङ्कटविजयरामराजनामधेयस्य क्षेमश्चेष्टकाम्याद्धफलमञ्चाष्टकाम्याद्धफलदत्यब्धम् अश्वरोजमानस्य कटिपालगोत्रोद्भवस्य रामकृष्णनामधेयस्य नागिनीनामदेवत्यः सहकुटुम्बानां क्षेमश्चर्य दैत्यविजयाभायोरोग्यप्रयाभिनामञ्चाष्टकाम्याद्धफलदत्यब्धम् रुद्राक्षगोत्रोद्भवस्य नागराजनामधेयस्य अलैक्यनामदेवत्यः कीर्तननामधेयस्य ऋत्विकानामदेवत्यः सनातनब्रह्मरजगोत्रोद्भवस्य दुर्गाप्रसादनामधेयस्य राजेश्वरीनामदेवत्यः साईरामनामधेयस्य अपर्णनामदेवत्यः आत्रेयगोत्रस्य सीतारामराजनामधेयस्य राधिकानामदेवत्यः भानुनामधेयस्य जस्मितानामदेवत्यः अश्वरोजमानस्य जनगणगोत्रस्य सीतामहालक्ष्मीनामदेवत्यः कृष्णारामनामधेयस्य राधाकुमारनामदेवत्यः अन्वयप्रवीणकुमारनामधेयस्य आञ्जनेयबाबुनामधेयस्य त्रिवेणीनामदेवत्यः विनयनामधेयस्य तेजरेणुश्रीनामदेवत्यः नकुलगोत्रस्य वेङ्कटरेड्डिनामधेयस्य राज्यलक्ष्मीनामदेवत्यः रघुरेखगोत्रस्य कृष्णारेड्डिनामधेयस्य लक्ष्मीप्रसन्ननामदेवत्यः अन्यकस्त्रीनामदेवत्यः अय्यन् शिवसाई राघवेन्द्ररेड्डिनामधेयस्य पेपालगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य सुनीतानामदेवत्यः सत्यानामदेवत्यः रमादेवनामदेवत्यः काश्यपगोत्रस्य चन्द्रशेखरनामधेयस्य मणिकुमारनामदेवत्यः श्रीवरलक्ष्मीनामदेवत्यः पुष्पगोत्रस्य सुरेशराजनामधेयस्य लक्ष्मीरमणनामदेवत्यः विजयम्मनामदेवत्यः मूलगोत्रोद्भवस्य अनर्थमहानामधेयस्य विजयलक्ष्मीनामदेवत्यः वेङ्कटप्रसादनामदेवत्यः वेङ्कटज्योतिकुमारनामदेवत्यः मोक्षश्री वेदांसिदानामदेवत्यः वेङ्कटमोहनरावनामधेयस्य कोत्तनोलगोत्रस्य त्रिनाथकुमारनामधेयस्य सुष्मानामदेवत्यः जनगणगोत्रस्य रङ्गैनायडनामधेयस्य माधवनामदेवत्यः प्रणयकुमारनामधेयस्य चन्द्रपालगोत्रोद्भवस्य रङ्गारेड्डिनामधेयस्य कृष्णवेणनामदेवत्यः ऐश्वर्यनामदेवत्यः मण्डेमूलगोत्रस्य त्रिलक्ष्मीनामदेवत्यः चरन्तेजनामधेयस्य अक्षन्द्रगोत्रस्य रङ्गारवनामधेयस्य राज्यलक्ष्मीनामधेयस्य चिरञ्जीवनामधेयस्य अविनाशनामधेयस्य धरणीनामदेवत्यः अन्यमनामदेवत्यः मण्डकुलगोत्रस्य भद्रकिरीटनामधेयस्य शशिकलनामदेवत्यः लक्ष्मीप्रियाङ्गनामदेवत्यः लक्ष्मीप्रसन्ननामदेवत्यः अश्वरोजमानस्य झरणीरगोत्रस्य नागेश्वरनामधेयस्य विजयलक्ष्मीनामदेवत्यः कनकपालगोत्रोद्भवस्य प्रसादरावनामधेयस्य सत्यवतनामदेवत्यः सुब्बारावनामधेयस्य कनकपालगोत्रस्य वेङ्कटजयहनुमन्तरावनामधेयस्य विजयकुमारनामदेवत्यः धनलक्ष्मीनामदेवत्यः पिण्डकुलगोत्रोद्भवस्य अच्चारावनामधेयस्य वेङ्कटनागलक्ष्मीनामदेवत्यः अमरगोपीनाथनामधेयस्य धनलक्ष्मीनामदेवत्यः जस्मितानामदेवत्यः किन्वितानामदेवत्यः कल्याणेन्द्रगोत्रोद्भवस्य सत्यनारायणरेड्डिनामधेयस्य सुजातनामदेवत्यः जीवनरेड्डिनामधेयस्य नितिनरेड्डिनामधेयस्य लक्ष्मीरेड्डिनामधेयस्य लक्ष्मीनामदेवत्यः नरेशकुमाररेड्डिनामधेयस्य स्वरूपनामदेवत्यः तिरुपतिरेड्डिनामधेयस्य सौजन्यनामदेवत्यः प्रणवीयनामदेवत्यः विनोदरेड्डिनामधेयस्य वेङ्कटरामनामदेवत्यः पेडिपालगोत्रस्य जमलयनामधेयस्य अलिवेलनामदेवत्यः वेङ्कटेश्वरनामधेयस्य दुर्गामल्लेश्वरनामदेवत्यः हेमश्री तन्मयश्रीनामदेवत्यः हन्विकानामदेवत्यः सिद्धेश्वरामायिङ्गवृक्षनामधेयस्य कमलनामदेवगोत्रस्य नागाञ्जनेयनामधेयस्य स्वाधीनामदेवत्यः हिलिपालगोत्रस्य किशोरनामधेयस्य त्रिलक्ष्मीनामदेवत्यः ऋतिकनामधेयस्य रसज्ञनामदेवत्यः कृष्णयनामधेयस्य भैवेनामदेवत्यः विकटगोत्रस्य कोटेश्वरनामधेयस्य भालम्मनामदेवत्यः रामाञ्जनेयनामधेयस्य वीराञ्जनेयनामधेयस्य पैडिपालगोत्रस्य गोपालरावनामधेयस्य श्रीदेवीनामदेवत्यः लीलाशङ्करनामदेवत्यः अलौकिकानामदेवत्यः दशनोलगोत्रस्य चिट्टम्मनामदेवत्यः नरसिरेड्डिनामधेयस्य पट्नालगोत्रस्य कृष्णारेड्डिनामधेयस्य वेङ्कटनरसिंहनामदेवत्यः भार्गवरेड्डिनामधेयस्य मधुरालगोत्रोद्भवस्य राजेशरेड्डिनामधेयस्य विजयलक्ष्मीनामदेवत्यः जन्मिकश्रीनामदेवत्यः
कुमारनावधूत्या लक्ष्मीनरसिंहनावधूत्या अश्रोजवारस्य अग्निलोकत्रस्य सीतारामनावधस्य तेजश्रीनावधूत्या ओंकारनावधस्य संतोषनावधस्य उल्लोकत्रस्य रामानावधस्य वीरेन्द्रप्रसादनावधस्य सुरेशनावधूत्या अभिरामनावधस्य उल्लोकत्रस्य नागेश्वरनावधस्य अन्नपूर्णावधूत्या वेणुबाबनावधस्य नवज्योतिनावधूत्या मेघनावधूत्या समदावशानावधूत्या रामकृष्णनावधस्य नव्यानावधूत्या त्रिनेनीनावधूत्या साई हेमन्तनावधस्य मजवण्डपत्रस्य दिनवाद्रनावधस्य नन्द्रनावधूत्या कौशिकानावधूत्या मधुनीनगोत्रस्य शिवकृष्णनावधस्य उल्लोकत्रस्य दिनवाद्रनावधस्य विजयलक्ष्मीनावधूत्या हरणीनावधूत्या मुरलीकृष्णनावधस्य जनकलगोत्रस्य दिनवाद्रनावधस्य वाणीतरङ्गनावधूत्या श्रीविद्यानावधूत्या विचारदत्तनावधस्य चिरनरसैनावधस्य नागरत्ननावधूत्या जग्गारवनावधस्य कृष्णकुमारनावधूत्या अजयकुमारनावधस्य दिव्यानावधूत्या गमनवचगोत्रस्य भजानावधस्य पद्मानावधूत्या कुमारनावधूत्या वासुदेवनावधस्य गमनवचगोत्रस्य रामनावधस्य कनकमनावधूत्या शिवैनावधस्य मल्लिपुरगोत्रस्य राजगृहनावधस्य अश्विनीनावधूत्या श्रीरमन्वितानावधूत्या पुट्नगोत्रस्य लक्ष्मणनावधस्य वेंकटरामनावधूत्या पिडिवारगोत्रस्य लक्ष्मणनावधस्य सीतानावधूत्या विजयशंकरनावधस्य जोगोत्रस्य सत्यनारायणनावधस्य राणीनावधूत्या अंजनावधूत्या भानुप्रकाशनावधस्य दुरारगोत्रस्य मुरलीकृष्णनावधस्य सीतामहालक्ष्मीनावधूत्या रामस्वरूपनावधस्य वेंकटवल्लीनावधूत्या लक्ष्मणनावधूत्या गंगाधरगोत्रस्य पुनरनावधस्य पार्वतीनावधूत्या मौलिकानावधूत्या वीरवेंकटनावधूत्या यलमञ्जुलगोत्रोद्भवस्य श्रीनिवासरेड्डिनावधस्य उमारानावधूत्या मनोजरेड्डिनावधस्य जरणीनगोत्रस्य त्रिपुरानावधस्य लक्ष्मीनावधूत्या ऋषिकनावधस्य रवित्नावधस्य गौचवारगोत्रोद्भवस्य रमेशनावधस्य रमादेवनावधूत्या विनयनावधस्य योक्षनावधस्य मधुरेरगोत्रस्य सूर्यारवनावधस्य रमादेवनावधूत्या वेंकटेश्वरावनावधस्य वडिवारगोत्रस्य वेंकटेश्वरावनावधस्य चित्तमनावधूत्य रामकृष्णनावधस्य प्रतान्तिनावधूत्या दीक्षिकानावधूत्या रघुवरगोत्रस्य वेंकटेश्वरावनावधस्य विजयलक्ष्मीनावधूत्या उदगोलगोत्रस्य कृष्णार्घनावधस्य नागमनावधूत्या हरिकानावधूत्या हार्दानावधूत्या कलगोत्रगोत्रोद्भवस्य नरसिंहनावधस्य चित्तमनावधूत्या रघुवरमाना पुनरेकक्षयगोत्रोद्भवस्य विष्णुवत्रनावधस्य सीतामहालक्ष्मीनावधूत्या वासवेनावधूत्या कृष्णानावधूत्या कृष्णकुमारनावधूत्या महादेवगोत्रस्य वेंकटेश्वरनावधस्य वरीमनावधूत्या वासुभावनावधस्य शान्तप्रियनावधूत्या यशवन्तनावधस्य हरिभावनावधस्य द्रावणेनावधूत्या द्रोणेनावधूत्या कमलवाजगोत्रस्य दृढवादनावधस्य नागरत्नावधूत्या वेंकटेश्वरनावधस्य सुमलतानावधूत्या जन्मगोत्रस्य दृढनावधस्य कुमारनावधूत्या बालकृष्णनावधस्य मानसनावधूत्या पुरगतिरगोत्रस्य हरिकृष्णनावधस्य लक्ष्मीनावधूत्या लोहिताश्रीलास्यनावधूत्या लीलावतीनावधूत्या हैडबालगोत्रोद्भवस्य भारतनावधूत्या दुर्गाप्रसादनावधस्य लक्ष्मीनावधूत्या देशगोत्रोद्भवस्य ललिता त्रिनाथनावधस्य ललिता भवानावधूत्या जुण्डजयकृष्णनावधस्य काशीवचनाथगोत्रस्य रामाचरणनावधस्य कृष्णमाचरणनावधस्य दुर्गमनावधूत्या मङ्गलक्ष्माचरणनावधस्य सुनीतनावधस्य उमामणिकण्डवृद्ध्यनावधस्य भूतानावधूत्या गङ्गागोत्रस्य रामकृष्णनावधस्य प्रवीरनावधूत्या वज्रगोत्रस्य भास्कररावनावधस्य रङ्गरमनावधूत्या वेंकटेश्वरनावधस्य पद्मानावधूत्या लैक्यनावधूत्या महासुधानावधूत्या कमलनावधस्य श्रीनिवासरावनावधस्य वल्लभनावधूत्या उपेन्द्रनावधस्य वेंकटनारायणनावधस्य कमलनावधस्य नागराजनावधस्य नागराजनावधस्य केदाद्रीनावधस्य उपान्यकुमारनावधस्य नागेन्द्रगोत्रस्य रामारावनावधस्य वीरराघवनावधस्य कुजोरवावनावधस्य रविकुमारनावधस्य पुट्नगोत्रस्य त्रिवेङ्कटकोटि हरिहरारेड्डिनावधस्य त्रिवेणीनावधस्य रमावृत्तिनावधस्य पिडिबालगोत्रोद्भवस्य बालरङ्गारावनावधस्य राजेश्वरीनावधस्य यशवन्तनावधस्य रोहितनावधस्य गमनवाचगोत्रस्य नागचन्द्रकेश्वरावनावधस्य भवाननावधस्य नागेन्द्रगोत्रस्य कृष्णारावनावधस्य भारतनावधस्य मल्लिकार्जुननावधस्य पामरोरगोत्रोद्भवस्य वेंकटरत्नकुमारनावधस्य जडरावधस्य नन्दलक्ष्मणनावधस्य विष्णुनगोत्रस्य कुसुमनगोत्रस्य दैतराजनावधस्य पर्वतीनावधस्य वेदश्रेयानावधस्य श्रीवरजनावधस्य श्रीवरजनावधस्य हरधरोजनावधस्य पिडिबालगोत्रस्य वेंकटेश्वरावनावधस्य रणकुमारनावधस्य मनोजकुमारनावधस्य सुप्रियानावधस्य भोगञ्जगोत्रस्य नागेश्वरावनावधस्य राजेश्वरीनावधस्य गोपीनावधस्य सरस्वतीनावधस्य नागभावनावधस्य कल्पनावधस्य कमलनावधस्य वेंकटेश्वरावनावधस्य त्रिदेवीनावधस्य विश्वतेजनावधस्य मधुनेरगोत्रस्य वेंकटरामारावनावधस्य वाणीनावधस्य अनिलकुमारनावधस्य सुरेशनावधस्य शिवगोत्रस्य कुमारनावधस्य काव्यानावधस्य दीक्षानावधस्य योगेशनावधस्य हेमनावधस्य विप्लवगोत्रस्य सूर्यनागेश्वरावनावधस्य सुनीतनावधस्य लक्ष्मीराजेजनावधस्य अक्षन्द्रगोत्रस्य नागेश्वरावनावधस्य नागमणनावधूत्या वेंकटकिशोरनावधस्य साईरोपनावधूत्या किशोरबाबनावधस्य साईरोहिणावधूत्य भविष्यानावधूत्य जनगणगोत्रस्य चैतन्यकुमारनावधस्य कवलीनावधूत्या भवांशनावधस्य सरोजवारस्य कल्याणगोत्रस्य सीतारनावधस्य पद्मावतीनावधूत्य रम्यानावधूत्य विनोदनावधस्य प्रजान्द्रनावधस्य श्रावणीनावधूत्य गुडिबालगोत्रस्य जडवासनावधस्य श्रीयेन्द्रनावधूत्य सायात्तिकनावधस्य श्रीयाध्यानावधूत्य विप्लवगोत्रस्य वानजोध्यनावधस्य श्रीलतानावधूत्य कृष्णाजोदनावधस्य भारतनावधूत्य इनोगोत्रस्य वेंकटेश्वरावनावधस्य सुनीलकुमारनावधस्य मौलिकानावधूत्य लास्यानावधूत्य तरुणकुमारनावधस्य बिम्बारगोत्रस्य सत्यनारायणनावधस्य विजयलक्ष्मीनावधूत्य स्नेहानावधूत्य
मोञ्जगरगोत्रस्य श्रीनिवासरावनामधस्य राजलक्ष्मीनामधस्य कस्तूरीनामधस्य चन्द्रगोत्रस्य श्रीनिवासरावनामधस्य कोटेश्वरीनामधस्य श्रीकान्तनामधस्य काव्यश्रीनामधस्य अश्रहोजमानस्य पुलिगोलगोत्रोद्भवस्य नागेश्वरावनामधस्य रामराज्योनामधस्य श्रीनिवासनामधस्य सुधारनामधस्य चैतन्यादित्यरोषन्नामधस्य रुद्रनामधस्य वेङ्कटेशनामधस्य अम्बरगोत्रस्य रमानामधस्य राकेशनामधस्य यमुनागोत्रस्य नागराजनामधस्य नौशानामधस्य रक्षितानामधस्य प्रत्नगोत्रस्य वेङ्कटकुमारनामधस्य कुबलिकानामधस्य लोकेश्वराजनामधस्य अश्रहोजमानस्य राजगोत्रस्य विच्चयनामधस्य सत्यवतनामधस्य वेङ्कटेश्वरनामधस्य साम्राज्योनामधस्य लोकेशनामधस्य पवनकुमारनामधस्य जनकगोत्रस्य कृष्णचन्द्रनामधस्य दुर्गाभोगनामधस्य लेखनस्पन्दनामधस्य धरणिकुमारसहस्रनामधस्य जनप्रगोत्रस्य लक्ष्मीनामधस्य लक्ष्मीनामधस्य पवनकल्याणनामधस्य वर्षिरानामधस्य प्रवीणकुमारनामधस्य नरेन्द्रगोत्रस्य सञ्जयवरनामधस्य सीतमनामधस्य तन्ननामधस्य तनोजानामधस्य घटनागोत्रस्य मोहननामधस्य पार्वती पद्मावतीनामधस्य राजगोपालनामधस्य अस्रोजमानस्य काश्यपगोत्रोद्भवस्य मुरलीमोहननामधस्य नागलक्ष्मी पद्मावतीनामधस्य गायत्रीपूर्वनामधस्य श्रीकृष्ण श्री साई कृष्णचैतन्यनामधस्य गोत्रस्य वेङ्कटेश्वरनामधस्य मङ्गलारनामधस्य ऐक्यनामधस्य मधुरगोत्रस्य चैतन्यनामधस्य नागकृष्णवेणनामधस्य ऋतुश्रीनामधस्य पब्बालगोत्रोद्भवस्य साम्बदेवनामधस्य सरोजनामधस्य रघुशङ्करनामधस्य कलावतीनामधस्य गीताश्रीनामधस्य घनशिवांशनामधस्य पेडबालगोत्रस्य प्रवीणकुमारनामधस्य सूर्यकान्तनामधस्य लिखितानामधस्य आर्यवेलगोत्रस्य सत्यनारायणनामधस्य ऋतुकुमारनामधस्य रविकान्तनामधस्य साहित्यपूर्णनामधस्य प्रधान्तनामधस्य अय्यगारगोत्रोद्भवस्य नागराजनामधस्य ज्योतिनामधस्य प्रज्ञश्रीनामधस्य गगनश्रीतुनीतनामधस्य भूतगोलगोत्रस्य हर्षवर्धननामधस्य श्रीनव्यानामधस्य कृष्णारेड्डिनामधस्य जयजमनामधस्य पेब्बालगोत्रस्य सत्यनारायणनामधस्य वाणीश्रीनामधस्य गोरजाकृष्णनामधस्य बद्रीनाथनामधस्य सरस्वतीनामधस्य उल्लोटगोत्रस्य रामकोटेश्वरनामधस्य कवितानामधस्य हरीशनामधस्य उल्लोटगोत्रस्य वेङ्कटेश्वरनामधस्य श्रीलतानामधस्य मनेशनामधस्य अश्रोजमानस्य पार्कत्वमार्गोत्रोद्भवस्य चन्द्रानायकनामधस्य द्वारेबाईनामधस्य शिवचन्द्रप्रियनामधस्य धृतचन्द्रप्रियनामधस्य गुट्टनगोत्रोद्भवस्य ज्ञानारेड्डिनामधस्य आदिलक्ष्मीनामधस्य सुन्दरनागताम्रेड्डिनामधस्य कोटगोलगोत्रोद्भवस्य वेङ्कटेश्वररेड्डिनामधस्य श्री सदज्योतिनामधस्य जयजगन्नाथरेड्डिनामधस्य नकुलगोत्रोद्भवस्य कोटिरेड्डिनामधस्य रामनामधस्य सत्यनारायणरेड्डिनामधस्य कृष्णकुमारनामधस्य वेदनागरेड्डिनामधस्य विजयलक्ष्मीनामधस्य मुकुलगोत्रस्य बाबरेड्डिनामधस्य देवकीनामधस्य विनयशङ्करेड्डिनामधस्य वेङ्कटेश्वररेड्डिनामधस्य चरणादित्यारेड्डिनामधस्य पुट्नाथगोत्रस्य कुण्डारेड्डिनामधस्य अरुणानामधस्य किशोरेड्डिनामधस्य मधुरगोत्रस्य राधमनामधस्य तिरुपतिरेड्डिनामधस्य रोषानामधस्य मोहनकृष्णनामधस्य मणिकण्ठकृष्णवेङ्कटेड्डिनामधस्य जलडेरगोत्रस्य सत्यनारायणनामधस्य प्रमेलनामधस्य तेजोरामपत्रपरमहंसनामधस्य देवदानामधस्य काव्यानामधस्य जनकगोत्रस्य साईवामनामधस्य रुक्मिणीनामधस्य पद्मनेलगोत्रोद्भवस्य ऋतुहरामधस्य राधमनामधस्य जगदीशनामधस्य बालाजीनामधस्य मधुरगोत्रस्य विच्चिरेड्डिनामधस्य श्रीलक्ष्मीनामधस्य पेडबालगोत्रोद्भवस्य पुल्लारावनामधस्य कनकदुर्गाकुमारनामधस्य मीनाक्षीनामधस्य विपलगोत्रोद्भवस्य क्रान्तिकुमारनामधस्य सरितानामधस्य साईशुभाषनामधस्य दिव्याञ्जलिनामधस्य विवृतगोत्रस्य नरेन्द्रनामधस्य सीतामहालक्ष्मीनामधस्य लक्ष्मीकुमारनामधस्य गुरुकार्तिकनामधस्य क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिमनावञ्च इष्टकाम्यार्थफलसिद्ध्यर्थम् मनाभीष्टाफलसिद्ध्यर्थम् श्री उषापत्नेजाय समेत श्री सूर्यनारायणस्वामिदेवताभ्यो नमो नमः श्री सूर्यनारायणस्वामिदेवताभ्यो नमो नमः यदाशक्ते एकवाराभिषेकाञ्च करिष्ये एकवाराभिषेकाञ्च करिष्ये ॐ ध्यानौ ॐ अन्द्रौ ॐ ध्यानौ ॐ ध्यानौ ओम ध्याये सदा सवृतमण्डलमध्यवर्ते नारायण स्फुरसिजासनदन्नविष्ट केयूरवान् मकरकुण्डलवान् क्रीडे हरे हिरण्मयवपुः द्रुतजङ्गचक्रः पद्मादनः पद्मकरः पद्मगर्भ समुद्भवेः सप्तास्वारद रततं तस्याद्युभय स्वास्यदारवेः श्री उषापद्मनेजाय समेत श्री सूर्यनारायणस्वामिदेवताभ्यो नमो नमः ध्यायामि ध्यानान् पुष्पाञ्जलिं दर्पयामि ध्यायामि ध्यानान् पुष्पाञ्जलिं दर्पयामि आवाहयामि ओम सहस्रशीर्षः भुजः सहस्राक्षः सहस्रपाद स्वभोमं विश्वगोरत्व अच्युतष्टदशाङ्गुलौ श्री उषापद्मनेजाय श्री सूर्यनारायणस्वामिदेवता आवाहयामि आवाहं दर्पयामि पुरुषः वेदकं जल्पं यद्भोगं यश्च भव्यम्
उदामृतत्वस्तेदानः मदन्नेनाद्रोहदे श्रीभूषापद्मनेजाय श्रीसूर्यनारायणस्वामिदेवता नवरत्नकसंहादनान्नं पुष्पाञ्जलिं कृपयामि एतावानस्य महिमातोऽध्यायाविष्टपूर्यः पादोऽस्य पुष्पाभूतानि त्रिपादस्वावृतं देवे श्रीभूषापद्मनेजाय श्रीसूर्यनारायणस्वामिने नमो नमः पादयोः भाज्यं कृपयामि त्रिपादोद्भवते पूर्यः पादोऽस्य भगवात्मनः तथा विश्वं विक्रामदोजाधनानदनेभिः श्रीभूषापद्मनेजाय श्रीसूर्यनारायणस्वामिदेवताभ्यो नमो नमः हस्तयोः अर्घ्यं कृपयामि तस्माद्विराडयाय देवराजोऽजपूर्यः सजातोस्तरस्तदावस्ताद्भवदोवरः श्रीभूषापद्मनेजाय श्रीसूर्यनारायणस्वामिदेवतः मुखे आजमनीयं कृपयामि मध्वाज्येन समन्वितं च दजराधरन्नपादस्तनो भग्यादे मधुपर्कमर्पितमिदं हस्ते तव श्रीगुरुः श्रीमद्भक्तजनावनव्रतहरे श्रीभास्करे तस्मिन्नहम् अज्ञानान्द तवोऽहं मृतवते श्रीसूर्यनारायण श्रीभूषापद्मनेजाय श्रीसूर्यनारायणस्वामिने नमो नमः मधुपर्कां कृपयामि ॐ स्नान्नमो ॐ स्नान्नमो त्वमप्यायस्पदवेदेवस्पदस्तभवस्नयं बभावाजस्तरङ्गदे दरिद्रावन्नोगारजं विष्णोरस्पस्तवाजनः सुरविनामुगागरद्भरणः आयोगं रेदारजरू ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय ॐ नमो ॐ दष्टं योरावृडेवहे गातं यज्ञायागातं यज्ञपते दैवे स्वश्चरस्वरः स्वश्चर्मानरेभ्यः ऊर्ध्वं जगादवेशनं शं नो स्वद्वपदेः शं जषष्पदे ॐ जान्धिश्चान्धिश्चान्देः सहस्रदेरुजा भुरुजः सहस्राक्षस्सहस्रवाद् सभोमं विश्वदारत्वे अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यस्य भव्यं उदामृतत्वस्तेदानः यदन्नेनाद्रोहदे एतावानस्य महिव अतोऽध्यायागश्च पूर्वजः पादोऽस्येह भवात्मरः तथा विश्वं विक्रामतो शासनानसरेभिः